सन्ध्या भ्रातः, त्वं कथमसि? शुभ संध्या भगिनी, अहम् उत्तमम् अस्मि। आवां बहुदिनानां पश्चात् मिलावः। दीपा भगिनी कुत्र अस्ति? इतोपि भगिनी न आगता वा? क्षमस्व भ्रातः भगिनी, अहम् आगता। युवयोः नववर्षं शुभम् अस्तु। स्वागतं भगिनी, धन्यवादः। युवाभ्याम् अपि बहवः शुभाशयाः। युवयोः नववर्षस्य बहु अभिनन्दनानि। कल्याणी भगिनी, इदानीं यूयं पुणे नगरे स्था? आम्, वयं शनिवासरे रात्रौ 8 पुणे नगरम् आगच्छामः। त्वं कदा बेङ्गलूरु नगरं प्रत्यागच्छत्? अहं युगादि उत्सवानन्तरं सोमवासरे बेङ्गलूरु नगरं प्रत्यागच्छामि। साई किरण भ्रातः, भवान् युगादि उत्सवदिने किम् अकरोत्? आन्ध्रप्रदेशे अति आस्वादोत्सवः भवति युगादि-उत्सवः। प्रातः 6:30 वयं गृहे दैवपूजाम् अकुर्म। तदनन्तरं मम माता युगादि पच्चडी अयच्छत्। अनन्तरं साईबाबा दर्शनार्थं मन्दिरम् अगच्छाम। तत्र पञ्चाङ्गश्रवणम् अकुर्म। युगादि पच्चडी वा? युगादि पच्चडी इत्यस्य संस्कृते किं नाम इति जानासि वा? तस्य महात्म्यं किम्? निम्बकन्दलभक्षणम् इति संस्कृते। अस्माकं परिचयपाठ्यपुस्तके अपि एतस्य विषये एकः श्लोकः भवति। शतायुर्वज्रदेहाय सर्वसम्पत्कराय च सर्वारिष्टविनाशाय निम्बकन्दलभक्षणम्। निम्बकन्दलभक्षण स्वीकरणसमये एषः श्लोकः उच्यते। निम्बकन्दलभक्षणे 6 रसाः सन्ति। तथैव सर्वं मम जीवने सर्वं समतापूर्वकं गृहीतव्यम्। भगिनी, वयं मधुर उप्पट्टु अपि अखादम घृतेन सह। अति उत्तमम् आनन्दकरम् आसीत्। अधुना कल्याणी भगिनी, उप्पट्टु माहात्म्यं न पृच्छ, अहं तु न जानामि। चिन्तां न कुरु, न पृच्छामि। भ्रातः, अहम् उब्बट्टु जानामि। महाराष्ट्रप्रान्ते पूरण्पोली इति उच्यते। किं भ्रातः, त्वम् उब्बट्टु बहु खादित्वा निद्रालोकं गतवान् वा? कुम्भकर्णः इव। कुम्भकर्णः अपि लज्जितो भविष्यति। भोजनान्तरं मम निद्रा तावत् गाढम् आसीत्। किं वदसि त्वम्? अहं तूष्णीं विनोदं करोमि। त्वं वद, यूयं किम् अखादत नववर्षे? तव आसक्तिः खाद्यपदार्थे एव सर्वप्रथमा अस्ति। तथा न भगिनी, परन्तु अन्नेन वाव सर्वे प्राणामहीयन्ते इति किल। अस्तु, नववर्षं नवचैतन्यं ददातु इति मम प्रार्थना। धन्यवादः भगिनी भ्रातः, मम कार्यार्थं समयः जातः। पुनः संस्कृतकक्षायां मेलिष्यामः। धन्यवादः, पुनः मिलामः। पुनः मिलामः। राम राम। अस्माकं सम्भाषणं श्रुतवन्तः इति एतदर्थं युष्मभ्यं सर्वेभ्यः धन्यवादाः। अधुना अहं मम तथा मम सहपाठिनां परिचयं करिष्यामि। मम नाम कल्याणी, पुणे नगरम्। एषः साई किरण भ्राता, बेङ्गलूरु नगरतः। राम राम। सा दीपा भगिनी, चेन्नै नगरतः। राम राम। वयं गुरुराज भ्रातुः प्रेमवाणी संस्कृतकक्षायाः छात्राः स्मः। राम राम।